सेतुः यस्तत्तज्जो यस्तन्नन तज्जो यस्तन्न तन्नन तत्तन्न वेद वेदन तत्तन्न वेद न वेद वेदन न वेद किं किं वेदन न वेद किं वेद किं किं वेद वेद कि वृचा ऋचा किं वेद वेद कि वृचा कि वृचा ऋचा किं कि वृचा करिष्यति करिष्यति ऋचा किं कि वृचा करिष्यति ऋचा करिष्यति करिष्यति ऋचा ऋचा करिष्यति ये करिष्यति ऋचा ऋचा करिष्यति ये करिष्यति ये करिष्यति करिष्यति य इति ये करिष्यति करिष्यति य इति ये यदित्तत्तदित्ये य इत्तत् इत्तत्तदित्तत् विदुर्विदुस्तदित्तद्विदुः तद्विदुर्विदुस्तत्तद्विदुस्ते ते विदुस्तत्तद्विदुस्ते विदुस्ते ते विदुर्विदुस्तजिमे ते विदुर्विदुस्तजिमे तजिमे ते तजिमे सं समिमे ते तजिमे सं